हरि ओं श्रीगुरुभ्योन्नमः लेट् स्टार्ट्स् वित् ध्यानश्लोकम् नारायणं सुरगुरुं जगदेकनाथम् भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभूमाद्यमीशम् वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम् नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासम् ततो जयमुदीरयेत् यज्ञशिष्टामृतभुजः यज्ञशिष्टामृतभुजः यान्ति ब्रह्मसनातनम्

यज्ञशिष्टामृतभुजः यान्ति ब्रह्मसनातनम् नायं लोकोऽस्त्ययज्ञस्य कुतो न्यः कुरु सत्तम यज्ञशिष्टामृतभुजः यान्ति ब्रह्मसनातनम् नायं लोकोऽस्त्यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहु एवं बहुविधायज्ञाः वितता ब्रह्मणो मुखे वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे एवं ज्ञात्वा विमोक्ष्यसे एवं बहुविधा वितता ब्रह्मणो मुखे कर्मजान विधितान सर्वान एवं ज्ञावा विमोक्ष्यसे एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् श्रेयान् द्रव्यमयाद्यज्ञात् श्रे ज्ञानयज्ञः

श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप

उपदेक्षन्ति ते ज्ञानम् उपदेक्ष्यन्ति ते ज्ञानम्नस्तत्त्वदर्शिनः ज्ञानिनस्तत्त्वदर्शिनः तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः तद्विद्धिप्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः पुनर्मोहम् यज्ञात्वा पुनर्मोहम् एवं यास्यसि पाण्डव एवं यास्यसि पाण्डव येन भूतान्यशेषेण येन भूतान्यशेषेण यि यज्ञात्वा यज्ञात्वान पुनर्मोऽहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्षसात्मन्यथोमयि यज्ज्ञात्वा न पुनर्मोऽहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथोमयि अपि चेदसि पापेभ्यः

अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव ऋजिनम् सन्तरिष्यसि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निः भस्मसात् कुरुतेऽर्जुन भस्मसात् कुरुतेऽर्जुना ज्ञानाग्निस्सर्वकर्माणि ज्ञानाग्निस्सर्वकर्माणि भस्मसात् कुरुते तथा भस्मसात् कुरुते तथा यथैधांसि समिद्योऽग्निः भस्मसात् कुरुतेऽर्जुन सर्वकर्माणि भस्मसात् कुरुते तथा यथैधांसि समि समिध्योऽग्निः भस्मसात् कुरुतेऽर्जुन सर्वकर्माणि भस्मसात्कुरुते तथा ज्ञानेन ज्ञानेन पवित्रमिह, विद्यते। पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः सिद्धः कालेनात्मनि विन्द्यति कालेनात्मनि विन्दति न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत् योगसंसिद्धः न हि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत् स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानम् श्रद्धावान् लभते ज्ञानम् परां शान्तिम् ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिग छति अचिरेणाधि गच्छति श्रद्धावान् लभते ज्ञानं तत्परस्य यतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम अचिरेणाधि गच्छति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानम् लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्दधानश्च श्चाश्रद्धधानश्च संशयात्मा विनश्यति संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः न सुखं संशयात् मनः अज्ञश्च श्रद्धदानश्च संशयात्मा विनश्यति नयम् लोकोऽस्ति न परः न सुखं संशयात् ग्नयाश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणम् ज्ञानसञ्चिन्न संशयम् ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय निबध्नन्ति धनञ्जय योगसंन्यस्तकर्माणम् ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय योगसन्यस्तकर्माणम् ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतम् तस्मा तस्मा ऋत्स्थं तस्मा ज्ञानासि ज्ञानासिनात्मनः ृत्स्थं ज्ञाना सिन सोरि ज्ञानासिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोतिष्ठत आतिष्ठोत्तिष्ठभारत तस्मादज्ञानसम्भूतम् हृत्स्थम् ज्ञानासिनात्मनः चित्त्वैनम् संशयम् योगम् आतिष्ठोतिष्ठभारत तस्मादज्ञानसम्भूतम् हृत्स्थम् ज्ञानासिनात्मनः चित्वैनं संशयं योगम् आतिष्ठो तिष्ठ भारत श्रीकृष्णार्पणमस्तु सोरि वि हाव् टु गो थ्रूम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः श्रीकृष्णार्पणमस्तु नळनिजि केन् यु रिपीट् दिस् पार्ट् प्लीस् ओके शुर् ओम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे ज्ञान योगो नाम चतुर्थो अध्यायः कृष्णार्पणमस्तु थैंक यू नलिनी जी थैंक यू या नाउ वी विल गो टू प्रैक्टिसिंग लास्ट वीक्स श्लोकास

यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान्ये इन्द्रियाग्निषु जुह्वती सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वतिज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्तथापरे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः अपाने जुह्वति प्राणं प्राणे पाने तथापरे प्राणापानगति रुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्यैते यज्ञविदः यज्ञक्षपितकल्मषाः शुभ थैंक यू पन्नागा जी इट वाज़ वंडरफुल सो लेट्स गो टू टुडे इज़ श्लोकास आह देवर इज़ स्मॉल करेक्शन इन या श्लोका नंबर थर्टी सेवेन इट हास टू बी आह यथाइ धामसी समाध्योग्नी ही भस्मसात कुरु तेरजुना द it is bhasma sat kurte arjuna it's not uh, our, uh, pronunciation is there in the shloka we have to omit this this one. yeah any also, I, also i was just going to say 39 verse uh, tat yeah. uh, i have a book where it says mat paraha so i don't whether um, there are different versions of it tat paraha mat paraha shraddha van labate gnanam mat samyate indriyah Oh, because it is in Holy Bhagavad Gita, it's Tatparaha Because that is there here in this lokah. Right, right, right. So I have a Prabhupada Acharya's book where it says Matparaha anyway, okay, just thought I'll point. Yeah, out. we have to check that because uh, it is. Let's let's uh, let's Does check. as it is, also says tatparaha on this. Right. So let's check this and then come back to you. So any other, any other? Uh... Sorry, vinajik uh, So in thirty-seven, that means the uh, the Ruki matra is not there. So Raki matra, so... uh... uh, so. Ra matra is not there. It's samidthaog bhasma bhasma. That drakki matra is not.

If there are no any other, uh, this, so any volunteers to start with? I'll start. Jetness Yanti Brahma Sanatam Sanatan Tanama Yanti Brahma Sanatanam Sanatanam. Sorry. यज्ञशिष्टामृतभुजः यान्ति ब्रह्मसनातनं नायं लोगोऽस्त्य यज्ञस्य कुतोन्य कुतोन्यः कुरु सप्तम एवं बहुविधा यज्ञाः ब्रह्मणो मुगे कर्म ज्ञान्विद्वितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्य ज्ञात् परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धिः प्रणिपाते न सेवया उपदेशंतिते ते ज्ञानं सत्वदर्शिना हा ज्ञातवाना पुनः मुहम् एवम् यास्यसि पांडवा दृश्य. दृश्यस्यात्मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्लवेनैव वृजिनंष्यति सन्तरिष्यसि यथैधांसि स भस्मसाकृ भस्म सात कुरु तेजुन नानाग्नि सर्व कर्माणी तथा कुरुते कुरुते तथा भस्म कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतोन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति ग्नश्चाश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणम् ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि निभद्नन्ति धनंजय देवलजी तस्मात् ज्ञानस्संभूतं संभूतं रुत् रुत, रुत्थं ज्ञानार्सिना नात्मनः तुवैनम संशयम् योगं आतिष्ठो तिष्ट भारत या कैन यू कंटिन्यू ओम तत्सद इति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्मविद्याया योगशास्त्रे

So, any other doubts? Any anything? Else, we'll close this session and just uh, come back with the chintana session. Thank you. Thank you. Thank, Thank you. Krishna <laughs>